Yes, ma'am. Yes, ma'am. Gopika Jeevanasthanam Govinda Govinda. सुनरामाच की जय। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। शुक्लांबरधं विष्णु शशिवर्धं चतुर्भुजं प्रसन्नवरदं ध्याये सर्वविघ्नप्रशान्तये। गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरु मे नमः। कलये सुन्दराकारं सदैकाप्यदर्शनम् अज्ञाननाशकं देवं सद्गुरुं मुरलीधरं। सरस्वती नमस्तुभ्यं वरदे काम्यरूपिणि विद्यारम्भं करिष्यामि सिद्धे भवतु मे सदा। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायां पतये नमः। नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। अन्नपूर्णि सदापूर्णि शङ्कर प्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देवी च पार्वती। श्रीराम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम राम वराङ्गने। करग्रे वसुते लक्ष्मी करमध्ये सरस्वती करमूले तु गोविन्दः प्रभके करदर्शनम्। गुरु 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 स्मरण करू गुरु चरण तमन के ध्यान करू। श्री गुरु मम गुरु सेवा करो जय गुरु भजन करो। गोपिका जीवसनम गोविंद गोविंद सुंदराकार मति की जय। Awesome, Japarini. Very good.